अधुना अस्माकं विश्व संस्कृत सम्मेलनस्य अन्तिमपर्व प्रचलति। निवेदयामि यत् यतोहि अस्माभिः तु कार्तज्ञं समर्पितमस्ति, तत्र त्रुटिनिमित्तमपि अस्माभिः भवतां पुरतः क्षमायाचना कृता अस्ति। अधुना निवेदयामि अस्यैव कार्यक्रमस्य यः मुख्यः सूत्रधारः, प्रमुखसूत्रधारः प्रोफेसर बनवाल विश्वाल महोदयः किञ्चित् स्वीयम् अभिमतं प्रकाशयिष्यति। अस्यैव विश्वविद्यालयस्य सदस्यपरिषदस्य निदेशकमहोदयः। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। महदिदं सौभाग्यम् अस्माकं परिसरस्य यत् इदं द्वितीयं विश्व संस्कृत सम्मेलनम् इदमिदानीम् अस्माकं परिसरे सम्पत्स्यते सम्पन्नताम् एष्यति। इदानीम् एषु दिनत्रयेषु विश्वस्य नैकेभ्यः देशेभ्यः नैके महान्तः विद्वांसः अत्र अस्माकं परिसरे आगत्य अस्माकं परिसरं पावनं कृतवन्तः। एतदेव सौभाग्यम् अस्माकं परिसरस्य। अहं मन्ये एतत् सर्वं भगवतः श्रीजगन्नाथस्य कृपया एव सम्भवति। अस्य कार्यक्रमस्य सूत्रधारः तु वस्तुतः आचार्याः सदानंद दीक्षितमहोदयाः सन्ति। एतेषामेव प्रस्तावः आसीत् यत् पुरीनगर्यां भवतामेव परिसरे इदं द्वितीयं विश्वसंस्कृतसम्मेलनं भवतु इति। अस्माभिः किमर्थं न अङ्गीकरिष्यते? यद् सौभाग्यं यदि स्वयम् आगत्य अस्मान् आमन्त्रयति, अस्माकम् अनङ्गीकारः कथं भवेत्? वयं न कारणं तत्र, तत् जगन्नाथः एव कारणम्। अहं जानामि अस्माकं परिसरेषु बहवः कार्यक्रमाः भवन्ति अद्यत्वे, तत्र वयं न कर्तारः, जगन्नाथः एव कर्ता। सः एव कारयति। विविधान् प्रसङ्गान् विविधान् अवसरान् आनीय अस्माकं समक्षं स एव जगन्नाथः उपस्थापयति। तस्य केवलं वयं निमित्तं भवेमः। अस्माकं मान्याः कुलपतयः आचार्यः श्रीनिवास बर्खेडी महोदयाः सर्वदा शैक्षिककार्यक्रमान्, शोधकार्यक्रमान्, सांस्कृतिककार्यक्रमान्, सामाजिककार्यक्रमान् अपि प्रोत्साहयन्ति। यस्य कस्यापि प्रस्तावः भवतु, यावत् कर्तुं शक्यते तैः क्रियते एव। एते आचार्याः सदानंद दीक्षितमहोदयाः तु परमसुहृदः भवन्ति। एते ज्येष्ठाः सन्ति अस्माकं कुलपतिभ्यः, किन्तु सुहृदः भवन्ति। एतेषां प्रस्तावः भवति चेत् तत्रापि अनङ्गीकारः कथं भवेत्? अतः एतत् सर्वं जगन्नाथस्य कृपया, हम अस्माकं कुलपतेः आचार्य श्रीनिवास बर्खेडी महोदयस्य कृपया एतत् सर्वं जातम्। अस्माकं मार्च मासे व्यस्तता आसीत्, अतएव कदाचित् त्रुटिः अस्ति अस्माकम् अस्ति। वस्तुतः भवन्तः सर्वे अस्माकं गृहे सन्ति। अत्र यदि असौविध्यं भवति तर्हि अस्माकमेव त्रुटि, अस्माकमेव दोषः। सदानंद दीक्षितमहोदयानां दोषो भवितुं नार्हति। वयमत्र ते सन्ति, आतिथेयं ते कुर्वन्ति,
किन्तु अस्माकं गृहे यदा भवति अस्माकं दायित्वं भवति यदि कुत्रचित् त्रुटयः भवन्ति दोषाः भवन्ति ताः त्रुटयः ते दोषाः अस्माभिः दूरीकरणीयाः आसन् दूरीकृताः अपि यथा शक्यं परन्तु मानवकर्मसु सर्वदा एव दोषाः भवन्त्येव दोषाः यदि न भवन्ति तर्हि वयं न मानवाः वयं देवाः भविष्यामः वयं न देवाः वयं मानवाः अतः त्रुटयः भवन्ति यथा आचार्य दीक्षितमहोदयैः उक्तं लोकभाषा प्रचारसमितेः सर्वे ये संस्कृतविद्वांसः भवन्ति संस्कृतविद्यार्थिनः भवन्ति ते सर्वे परिवारजनाः ये परिवारजनाः तो परिवारे तो काठिन्यं भवति असौविध्यं भवति तद् वयं यदि स्वीकुर्मः तर्हि अत्र यदि किञ्चित् भवति तर्हि कथं न स्वीकुर्मः अहं व्यस्ततावशात् यद्यपि 3 दिनेषु सर्वेषु सत्रेषु अत्र न आसं तथापि अयं कार्यक्रमः सम्पूर्णः कार्यक्रमः लैव् भवति यदि कार्यक्रमः लैव् भवति विश्वे जः कोऽपि यत्र कुत्रापि उपविश्य इमं कार्यक्रमं अस्य कार्यक्रमस्य साक्षी भवति अहमपि यदा यदा अत्र भवामि यदा च अत्र न भवामि तत्र लैव् मध्ये कार्यक्रमं पश्यन् अस्मि यदा दिवसे समयः न लभ्यते तदा रात्रौ अपि तत् पुनः ब्याक् कृत्वा सर्वाणि कार्यक्रमाणि मया साक्षीक्रियन्ते एषः अवसरः अस्मभ्यम् आचार्य दीक्षितमहोदयैः प्रदत्तम् अत एव अस्माकं परिसरः अपि एतेषां ऋणी आचार्य श्रीनिवास बर्खेडे महोदयानाम् अपि परिसरः ऋणी भवतां सर्वेषां वयम् आधमर्यम् अङ्गीकुर्मः यद् भवन्तः सर्वे वस्तुतः विश्वसंस्कृतसम्मेलनं यद् भवति तस्य संकल्पना अस्माकं कुलपतिभिः उच्यते तत् संकल्पना 1 वर्षात् पूर्वं भवेत् एतत् 6 मासात् पूर्वं भवेत् एतत् मासत्रयात् पूर्वं भवेत् तथा एतैः तु प्रयासः कृतः वर्षारम्भात् कृतः एते सचिवाः सन्ति आचार्याः अरुणरञ्जनमिश्रमहोदयाः एतेषामपि प्रयासः तत्र वर्तते तेषां प्रयासस्तु पूर्वमस्ति अस्माकं प्रयासस्तु 15 दिवसेभ्यः वर्तते तद् एतावतः महतः कार्यक्रमस्य पृष्ठे 15 दिवसाः न भवन्ति वर्षं भवति मासाः भवन्ति तो मासाः वर्षं च एतेषां दिनान्येव अस्माकम् एतेषु दिनेषु अस्माभिः यत् किञ्चित् कर्तुं शक्यते तद् अस्माभिः कृतं विश्वहिताय संस्कृतम् एतद् विषये मया न वक्तव्यम् एतत् सम्पूर्तिसत्रं वर्तते अभिमतं कथनीयम् आसीत् अस्माकम् अभिमतं सन्तोषजनकम् अस्माकं क्लेशः नास्ति खेदः नास्ति अग्रे यदि संस्कृताय किञ्चित् करणीयं तर्हि क्षुद्रेषु प्रसङ्गेषु वयं यदि दुःखिनः भवेमः तर्हि अग्रे कार्यं कर्तुं न शक्नुमः अतः सर्वे सम्भूय वयम् अग्रिमं यद् विश्वसंस्कृतसम्मेलनं भविष्यति तदर्थं वयं यतामहे प्रचेष्टामहे अधिकं न वक्तव्यं तत्र भोजनकालः अपि समागतः अतः लोकभाषा प्रचारसमितिं तथा अस्माकं केन्द्रीयसंस्कृतविश्वविद्यालयं च धन्यवादैः सभाज्य विरमामि विस्तरात् धन्यवादाः। एतत् निश्चितमस्ति यत् आगामी विश्वसंस्कृतसम्मेलनं माता अमृतानन्दमयी आश्रमः कोल्लम केरले भविष्यति अस्मिन्नेव 29-30-31 दिनाङ्केषु 2026 दिनाङ्के अधुना अन्तिमं आशीर्वचनम् अभिमतं नारद सूक्तं पठिष्यति अस्माकं यः अस्य कार्यक्रमः तत्र कारणद्वयम् आसीत् एकं प्रमुखं यत् कारणम् आसीत् प्रोफेसर बनवाली मिश्र महोदयः ये अस्यैव
केन्द्रीयसंस्कृतविश्वविद्यालयस्य परिसरस्य अध्यक्षाः सन्ति, निदेशकाः सन्ति, ते तु तत्र मुक्तहस्तेन मुक्तमनसा मुक्तवचसा ते स्वीकृतवन्तः यत् वयम् एतत् कार्यम् अवश्यं सफलं करिष्यामः। ते स्वहस्तेन एव एकं पत्रं लिखितवन्तः केन्द्रीयविश्वविद्यालयस्य कुलपतिं प्रति यत् अस्य कार्यक्रमार्थं भवन्तः पूर्णं सहयोगं कुर्वन्तु इति। तस्मात् कारणात् केन्द्रीयसंस्कृतविश्वविद्यालयस्य नियमानुसारं यथा शक्ति ते अत्र किञ्चित् एतत् कार्यं सफलं कर्तुं ते किञ्चित् धनं केन्द्रीयविश्वविद्यालयस्य पूरी परिसरं प्रति दत्तवन्तः। सः एकः विषयः, तेषां मुक्तमनसा मुक्तमनसा मुक्तवचसा तेषां मुक्तहस्तेन अपि यः विचारः अत्र सुसम्पन्नः, तेनैव कार्यक्रमं सफलं कर्तुम् अस्माभिः साहसं प्राप्तं। साहसं पुंलिङ्गं वा नपुंसकलिङ्गं वा? साहसं वा? न साहसं भवान् न जानाति। साहसं प्राप्तं। साहसं भवितुम् अर्हति कदाचित्, मया सर्वत्र दृष्टं साहसमिति। अरे अत्रापि शास्त्रीयस्पर्धा करणीया अस्ति वा किं भवान् किं चिन्तयति? केवल अस्तु न तथा वयम् एवं अस्तु। द्वितीयतः कार्यक्रमस्य साफल्यस्य मूले यस्य भूयान् श्रमः आसीत्, भूयान् श्रमः सः भवति प्रोफेसर् सुशान्तकुमार राजमहोदयः। यद्यपि मम तेन सह कदा विवादो भवति, अहं गालिं ददामि किमपि कथयामि, तं प्रेरयामि प्रचोदयामि एवं भवति। तथापि किन्तु सः अहं तु चिन्तयामि प्रायः 10 दिनेभ्यः सः पूर्णं नाम दिवं रात्रि न किं रात्रि न न रात्रि रात्रिं दिवं सः पूर्णं समयं दत्वा एतत् कार्यं सफलं कर्तुं सः तत्र अग्रे आगतः। कार्यक्रमस्तु तदर्थं सफलः सञ्जातः। अस्माकं यः गणो अस्ति भवन्तः जानन्ति, अस्माकं गणस्तु पूर्णतः समर्पितः गणः। अतः समर्पितगणे ये कार्यं कुर्वन्ति तेषां तु प्रशंसनमपि अनावश्यकं। तथापि किञ्चित् केवलं सूचयामि, यथा डॉक्टर बिपिन बिहारी सत्पथी महोदय, यथा निरञ्जन साहु महोदय 15 दिनेभ्यः अजमेरतः आगत्य कटकनगरे स्थित्वा अस्माकं प्रकाशनविषये, अस्माकं निमन्त्रणपत्रविषये, अस्माकम् अन्येषां कार्यक्रमाणां विषये स पूर्णप्राणं कार्यं कृतवान्। अत्र विभूतिनारायण करस्तु सर्वेषु कार्येषु सः पृष्ठतः तिष्ठति, तस्य कदापि समानः न भवति, न वा स कदापि मञ्चे उपविशति, किन्तु लोकभाषा प्रचार समिति कीर्तिता राष्ट्रीय संस्कृत मेलने विश्वहिताय संस्कृतं हि क्षणे क्षणे राष्ट्रीय संस्कृत मेलने विश्वहिताय संस्कृतं हि क्षणे क्षणे। डॉक्टर कालीप्रसन्न सत्पथी महोदय। एका सूचना, अद्य मार्च मासस्य अन्तिमदिनाङ्कः भवति, भवन्तः जानन्ति आर्थिकवर्षस्य अन्तिमदिनं टीए विल अवश्यं प्रयच्छन्तु इति विनम्रं विनिवेदनम्। एमवी रमणा महोदय अस्ति वा? नास्ति, सायङ्काले अस्तु। अधुना फिलिप रुसेन्स्की महोदयः पोलाण्ड् देशे वार्सा विश्वविद्यालये संस्कृतम् अधीत्य तत्र PhD इति उपाधिं सम्प्राप्य ते अस्माभिः सह योजिताः सन्ति। अस्माकं विश्व संस्कृत संगठनस्य ते सन्ति यशस्विनः सचिवाः। अतः तथा अस्माकं कार्यं प्रचलति। अधुना लोकभाषा प्रचार समिति पक्षतः तेभ्यः प्राच्य विद्या भास्करः इति उपाधिः प्रदीयते।
अत्र नाम्ना तो लूसी गेस्ट उच्यते तस्याः किंसा दिव्य प्रभा इति नाम्ना अपि सुप्रसिद्धा अस्ति। वाराणस्यां साक्षात् काशी विश्वनाथस्य मंदिर समीपे तस्या पाठशाला अस्ति। पाठशालां चालयति। योगस्य संस्कृतस्य अपि विकासं कर्तुं सा पूरा पूरा खोली तस्या लोकभाषा प्रचार समिति केंद्रीय संस्कृत विश्वविद्यालय पक्षतः विश्व संस्कृत सम्मेलनावसरे श्रीमती लूसी गेस्त स्वामिनी दिव्य प्रभा महोदयाः प्राच्य विद्या भारती इति सम्मानेन विभूषिता। प्रोफेसर संगीता अग्रवाल महोदयः वस्तुतः दिव्यचक्षुष्मती सा तु तत्र मुजफ्फरपुरे एकस्मिन् विश्वविद्यालये संस्कृतम् अध्यापयति। अस्माकं संस्कृतभाषायाः संस्कृतेः संवर्धनार्थं सुतरां प्रयतमाना अस्ति। लोकभाषा प्रचार समिति केंद्रीय संस्कृत विश्वविद्यालय पक्षतः विश्व संस्कृत सम्मेलनावसरे प्रोफेसर संगीता अग्रवाल महोदयाः संस्कृत दिव्य प्रभा इति उपाधिना विभूषिता। संस्कृत दिव्य प्रभा माता लूसी गेस्ट भवति स्वामिनी दिव्य प्रभा, किन्तु एषा भवति संस्कृत दिव्य प्रभा। वस्तुतः संप्रति जस्याः सम्मानं भवति डॉक्टर संगीता अग्रवाल सा महामानवी अस्ति। सा नेत्रबाधिता सत्यपि मुजफ्फरपुरे लंगट सिंह महाविद्यालय संस्कृत विभागाध्यक्षा, पुनः दिल्ली विश्वविद्यालयतः एमए कक्षायां प्रथमं स्थानं प्राप्तवती। तदनन्तरं पीएचडी अपि दिल्ली विश्वविद्यालयतः कृतवती। मुजफ्फरपुरे आगत्य एकां संस्थां शुभम नाम्नीं संस्थां संस्थापितवती, जत्र प्रायः 100 नेत्रबाधिता छात्राः, मूकबधिर छात्राः, निर्धन छात्राः पठन्ति एव नहीं केवलं ते जीविकाम् अपि पठनात् परम् अर्जयन्ति। एतत् सर्वं कार्यं डॉक्टर संगीता अग्रवाल यत् सम्पाद्यते तस्मात् भारतस्य राष्ट्रपतिना 5 वर्ष पूर्वं राष्ट्रपति पुरस्कारेण समलङ्कृतायां बिहार प्रान्ते लोकभाषा प्रचार समित्याः अपि सा कार्यं पश्यति। अस्याः मनसि अस्ति यत् ज्याः खलु नेत्रबाधिता बालिकाः सर्वे संस्कृतं वदेयुः, एषा भावना अस्ति। तो एतस्मिन् कार्ये वयं सर्वे अस्याः सहयोगं करिष्यामः। बहुवर्धापनं डॉक्टर संगीता अग्रवाल। अस्माकं महान् आनन्दः यत् अद्यस्मिन् कार्यक्रमे अस्माकम् ओडिशा राज्ये संस्कृत शिक्षायाः या महती परंपरा वर्तते, तस्या परंपरायाः मूले येषाम् अतुलनीयं सहयोगं वयं प्राप्नुमः। विशेषतः ओडिशा राज्ये
संस्कृतशिक्षायाः सुरक्षार्थम् एका संस्था अस्ति संस्कृतमहामण्डलमिति। महामण्डलपक्षतः यदा यदा वयं तत्र गच्छामः तदानीं राज्यसर्वकारस्य समीपे सचिवालयं प्रति वा निर्देशालयं प्रति वा तदानीम् अस्माकं पुरतः संस्कृतस्य सुरक्षार्थं मातृवत् मातावत् यः सर्वदैव सहयोगं करोति, यथा माता यथा लालनं करोति पालनं करोति तथैव सा भवति सस्मिता पट्टनायक महोदयाः। अहं तु पट्टनायक महोदयां निवेदयामि, या अत्र अधुना अवरसचिवरूपेण सा कार्यं करोति। अतः निवेदयामि अत्र अस्माकं ये महामण्डलस्य सचिवाः महासचिवः श्रीमन्त आर्तत्राण महोदय अत्रापि आगच्छन्तु। वयमपि विश्वसन्तोषसम्मेलने तस्याः स्वागतं करिष्यामः, सम्वर्धनं ज्ञापयिष्यामः। अतः श्रीमती सस्मिता पट्टनायक महोदया कृपया आगच्छन्तु। वयमपि आशास्महे आगामिषु कालेषु अपि संस्कृतस्य संवर्धनार्थं तत्र तस्याः वरदहस्तः अवश्यम् अग्रे सरिष्यति। अधुना निवेदयामि अस्माकं सर्वे अस्माकं पूज्याः अतिथयः तत्र संवर्धनं ज्ञापयन्ति। कार्यक्रम साफल्यार्थम ये अत्र अहर्निशं सेवन्ते तेषां तासां सम्माननम् अधुना कुर्मः। किञ्चित् अग्रे आगच्छन्तु। नमिता बिशी, लक्ष्मीप्रिया सेठी, गायत्री बेहेरा, शिवानी बिशी, फणिभूषण मिश्र। कृपया शीघ्रम् आगच्छन्तु अग्रे। यतोहि ते सहयोगं कुर्वन्ति प्रातः आरभ्य रात्रौ प्रायतः 10 यावत्। तेषां कृते किञ्चित् सम्माननं क्रियते अस्माभिः। सर्वे तत्र नमिता बिशी, लक्ष्मीप्रिया सेठी, गायत्री बेहेरा, शिवानी बिशी, फणिभूषण मिश्र, अनन्तरं डॉक्टर प्रकाश मिश्र महोदय आगच्छतु। डॉक्टर प्रकाश मिश्र, डॉक्टर सनातन पंडा शीघ्रं शीघ्रं कृपया आगच्छन्तु। सस्मिता पट्टनायक, डॉक्टर प्रकाश मिश्र, डॉक्टर सनातन पंडा 3 मार्गण गच्छन्तु। सनातन पंडा 3 मार्गण गच्छन्तु। सस्मिता पट्टनायक आगत बा। सस्मिता पट्टनायक, सुशांत चटर्जी, सुशांत चटर्जी, दीनबंधु दास, दीनबंधु दास, दीनबंधु दास शीघ्र आगच्छतु। सुशांत चटर्जी, हाँ ब्रह्मपुर। ये सर्वे अस्माकं परिवार सदस्याः भवन्ति।
सपन कुमार चक्रवर्ती सन्ति वा? सपन कुमार चक्रवर्ती, डॉक्टर सरिता विश्वकर्मा, डॉक्टर सरिता विश्वकर्मा, नमस्ते। दीनबंधु होता, डॉक्टर दीनबंधु होता, सस्मिता मिश्र, सस्मिता मिश्र, दीनबंधु होता महोदय आगच्छन्तु। सस्मिता मिश्र, डॉक्टर काली प्रसाद मिश्र, डॉक्टर काली प्रसाद मिश्र पश्चिमबंगतः कलिकतातः समागतः सन्ति। सस्मिता मिश्र आगच्छतु। बहुत दीनबंधु होता है, एक एक गच्छतु। एतेषाम् अग्रे गच्छन्तु। सरिता विश्वकर्मा भवति भगिनी। आगच्छतु आगच्छतु। सर्वेषां कृते धन्यवादं कृतज्ञतां च विज्ञापयामि। एतेषां सहयोगेन अस्माकं कार्यक्रम अग्रे सरति।